श्लोक नमस्ते राजेन्द्र दत्तात्रेय दयानिधे स्मृतिं ते देहि मां रक्षा भक्तिं ते देहि मे धृतिम् ॐ योगिराजाय नमः अद्वयानन्दरूपाय धराय च योगिराजाय देवाय श्रीदत्ताय नमो नमः त्रिवरदाय नमः मालाकमण्डलुदरः करपद्मयुग्मे मध्यस्थपाणियुगले ढमरुत्रिशूले यन्यस्थौर्ध्वकरयोः शुभशङ्खचक्रे वन्दे तमत्रिवरदं भुजषट्कयुक्तम् ॐ दत्तात्रेयाय नमः दत्तात्रेयं शिवं शान्तम् इन्द्रनीलनिभं प्रभुम् मायारतं देवम् अवधूतं दिगम्बरं भस्मोद्धूलितसर्वाङ्गं जटाझूटदरं विभुं चतुर्बाहुमुदाराङ्गं दत्तात्रेयं नमाम्यहम् ॐ कालाग्निशमनाय नमः ज्ञानानन्दैकदीप्ताय का कालाग्निशमनाय च भक्तारिष् विनाशाय नमोऽस्तु परमात्मने ॐ योगिजनवल्लभाय नमः योगविज्जननाथाय भक्तानन्दकराय च दत्तात्रेयाय देवाय तेजोरूपाय ते, ते नमः ॐ लीलाविश्वम्भराय नमः पूर्णब्रह्मस्वरूपाय लीलाविश्वम्भराय च दत्तात्रेयाय देवाय नमोऽस्तु सर्वसाक्षिणे ॐ सिद्धराजाय नमः सर्वसिद्धान्तसिद्धाय देवाय परमात्मने सिद्धराजाय सिद्धाय मन्त्रदाप्त्रे नमो नमः ॐ ज्ञानसागराय नमः सर्वत्राज्ञाननाशाय ज्ञानदीपाय चात्मने सचिदानन्दबोधाय श्रीदत्ताय नमः ॐ विश्वम्भरावधूताय नमः विश्वम्भराय देवाय भक्तप्रियकराय च भक्तप्रियाय देवाय नामप्रियाय ते नमः ॐ मायामुक्तावदूताय नमः मायामुक्ताय शुद्धाय माया, माया, माया गुणहराय ते शुद्धबुद्धात्मरूपाय नमोऽस्तु परमात्मने ॐ मायायुक्तावदूताय नमः सोमायागुणगुप्ताय मुक्ताय परमात्मने सर्वत्राज्ञाननाशाय देवदेवाय ते नमः ॐ आदिगुरवे नमः चिदात्मज्ञानरूपाय गुरवे ब्रह्मरूपिणे दत्तात्रेयाय देवाय नमोऽस्तु परमात्मने ॐ शिवरूपाय नमः संसारदुःखनाशाय हिताय परमात्मने दत्तात्रेयाय देवाय नमोऽस्तु परमात्मने ॐ देवदेवाय नमः सर्वापराधनाशाय सर्वपापहराय च दत्तात्रेयाय देवाय नमोऽस्तु परमात्मने ॐ दिगम्बराय नमः दुःखदुर्गतिनाशाय दत्ताय परमात्मने दिगम्बराय शान्ताय नमोऽस्तु बुद्धिसाक्षिणे ॐ कृष्णश्यामलकमलनयनाय नमः अखण्डद्वैतरूपाय निर्गुणाय गुणात्मने कृष्णाय पद्मनेत्राय नमोस् Para matar, maneiro.